ओम श्री गुरुभ्यो नमः। हरिः ओम। शुक्लांबरधरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः। गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी। विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। ध्यानं पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रम् राधासायमधिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अतः श्रीमन्नारायणीयम् षड्विंशतितमं दशकं गजेन्द्रमोक्षवर्णनम्। इन्द्रद्युम्न पाण्ड्यकण्डादिराज त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् तत्सेवायां मग्नधीरालुलोके नैवागस्त्यं प्राप्तमादित्यकामम् कुम्भो भूदिः सम्भृतः क्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति शप्त्वा तैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्रं त्वत्स्मृतिव्यक्तितन्यम् दुग्धाम्बोधेर्मध्यभाजित्रिकूटे क्रीडन् शैले द्यूतपोयवशाभिः सर्वाञ्जन्दोनत्यवर्तिष्ठशक्या तद्भक्तानां कुत्र नोत्कर्षलाभः स्वेन स्तेम्ना दिव्यदेशात्मशक्त्या सोऽयं शेदान प्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः सरस्यां यूथैः सार्धं तत्प्रणुन्नोभिरेमे हुहुस्तावद्देवलस्याभिशापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोषि स्वकानां तत्सेवाया वैभवाद्धुर्निरोधं युध्यस्तन्तौ वत्सराणां सहस्रम् वर्यं व्यदास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोक्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाव्यक्तन्निर्विशेषात्मनिष्ठम् स्तोत्रं श्रेष्ठं सोन्भगादीप्त दीत्परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशादेनाहि नाहमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगाताक्षारूढः प्रेक्षितो भूपुरस्तात् हस्तीन्द्रत्तं हस्तपद्मेन धृत्वा चक्रेण त्वं नक्रवर्यव्यदारीः गन्धर्वेऽस्मिन् मुक्तशापे सत्हस्ति त्वत्सारूप्यं प्राप्यते दीप्यते स्म एतत् वृत्तं त्वां च मां च प्रगेयः गायेत्सोऽयं गायेत्सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं तेन सार्धं गतस्त्वं धिष्ण्यौ विष्णो पाहि वातालयेश इति श्रीमन्नारायणीये गजेन्द्रमोक्षवर्णनं नाम षड्विंशतितमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ सप्तविंशतितमं दशकं श्री क्षीराब्धिमदन कूर्मावतारवर्णनम्। दुर्वासस्
सुरवनिताप्तदिव्यमाल्यम् शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमुदिते शशाभशक्रम् काक्षान्तिस्त्वदितर देवता शजानाम् शापेन प्रतितजरेत निर्जरेन्द्रे देवेष्वप्सरसुरजिदेषु निष्प्रभेषु शर्वाद्या कमलजमेत्य सर्वदेवाः निर्वाणप्रभव समं भवन्तमापुः ब्रह्माद्यैस्तुतमहिमा चिरन्तदानीं प्रादुष्यन् वरद पुरः परेण दाम्ना हे देवादिति च कुलैर्विदाय सन्धिं पीयूषं परिमततेति पर्यशास्त्वम् सन्धानं कृतवती दानवैः मन्तानं नैति मदेन मन्दराद्रिम् भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्तं विनिहितवान् पयःपयोधौ आदाय द्रुतमत वासुकिम्बरत्रां पातोदौ विनिहित सर्व जाले प्रारब्धे मतनविदौ सुरासुरैस्तैः व्याजात्वम्बुजगमुखे करोऽसुरारीन् क्षुब्धाद्रौ क्षुभित जलोदरे तदानीं दुग्धाब्धौ गुरुतर भारतो निमग्ने देवेषु व्यथिततमेषु प्रियैषी प्राणैषी कमटतनुं कठोरपृष्ठां वज्रादिस्थिरतरकर्परेण विष्णो विस्तारापरिगतलक्षयोजनेन अम्बोदे कुहरगतेन वक्ष्मणात्वं निर्मग्नं क्षितितदरानाथ मुन्निनेथ उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेथुर्दृढमिह सम्मदेन सर्वे आविश्यद्वितयगणेति सत्पराजे वैवश्यं परिशमयन् नवीवृदस्थान् उद्दामभ्रमणजवोन्नमद्गिरीन्द्रन् यस्यैक स्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरे शादयः दुद्भ्रान्ता नुनुरुपात्तपुष्पवर्षाः दैत्योगे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्थे कारुण्या तव किल देववारिवाहाः प्रावर्षन्नमर गणान् दैत्यसङ्गान् उद्भ्राम्यद्बहुतिमि नक्रचक्रवाले तत्राब्धौ चिरमतितेऽपि निर्विकारे एकस्तं करयुगकृष्टसर्पराजः तं राजन् पवनपुरेश पाहि रोगात् इति श्रीमन्नारायणीये क्षीराब्धिमथने कूर्मावतारवर्णनं नाम सप्तविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते अथ अष्टाविंशतितमं दशकम् अमृतोत्मतने कालकूटाद्युत्पत्तिवर्णनं लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं च धरलं तरलानलङ्कुरस्तात् जलधेरुद्विजगालकालकूटम् अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्नपफौ भवत्प्रियार्थम् विमतत्सु सुरासुरेषु जाता सुरभिस्तां ऋषिषु न्यदास्विधामन् अयरत्नमभूत ते भरत्नं द्रुदरुश्चाप्सरसः सुरेषु तानि
जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य या विलोलः सकलोऽपि स्पृह यां बभूव लोकः त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यधारीत् सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुति गीर्भिरभ्यषिञ्चन् अभिषेकजलानुपातिमुग्ध त्वदपाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलधार प्रमुखैस्ताममरादयोन्बभूषन् वरणस्रज मातभृङ्गनादां ददती सा कुजकुम्भमन्दयाना पदशिञ्चितमञ्जुनूपुरा त्वां फलितव्रीलविलासमाससाद गिरिशद्रुहिनादि सर्वदेवान् गुणवाच्योऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला पुरसा सरसा ममानितैनां भुवनानां जननीमनन्यभावाम् त्वदुरो विलसत्तदीक्षणश्री परिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहनविभ्रमा तदानीं मदयन्ती खलु वारुणी निराघात् तमसः पदवीमदात्ममेनाम् अतितं माननयामः तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे वहङ्कराभ्याम् अखिलार्थिं हरमारुतालयेश इति श्रीमन्नारायणीये अमृतमथने कालकूटात्युत्पत्तिवर्णनम् लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनम् चेति अष्टाविंशतितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। अथ एकोनविंशतितमं दशकम् अमृतोपलब्धि प्रकारवर्णनम् उद्गच्छ तस्तव करादमृतं हरत्सु दैत्येषु तान् शरणान् अनुमीय देवान् सद्यस्तिरोदधित देव भवत्प्रभावात् उद्यत् स्वयूत्य कलहादिचा बभूवुः श्यामामृचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलमङ्गुरां त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुला प्रतिययुस्त्व दुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामिमामित्यारूढरागविवशान वियाचतोमून् विश्वस्य ते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसितानतानीः मोदात्सुधा कलशमेषु ददत्सु सात्वं दुश्चेष्टितं मम सहध्वमिति ब्रुवाणा पङ्क्तिप्रभेद विनिवेशित देवदैत्याः लीलाविलासगतिभिः समदासुधां ताम् अस्मास्वियं प्रणयिनीत्यसुरेषु तेषु जोषं स्थितेष्वत समाप्य सुधां सुरेषु त्वं भक्तलोकवशघो निजरूपमेत्य स्वर्भानुमर्दपरिपीतसुधव्यलावीः तत्त्वत्थप्सुदाहरणयोग्यफलं परेषु दत्त्वा गते त्वयि सुरैः खलु ते व्यगृह्णन्
घोरेतमूर्च्छति रणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहाविरासीः त्वं कालनेमिमथ मालिमुखान् जगन्थ चक्रे जगान बलिजम्बबलान् स्वपाकान् शुष्काद्रदुष्करवधे नमुचौ चलूने फेनेन नारदगिरान्यरुणोरणं त्वम् योषावपुर्दनुज मोहनमाहितं ते श्रुत्वा विलोकनकुतूहलवान् महेशः कोदैः समं गिरिजया च गतः पतन्ते स्तुत्वा ब्रवीद विमतं तिरोदाः आरामसीमनि च कन्दुकघातलीला लोलायमाननयनाङ्कमणिं मनोज्ञाम् त्वामेष वीक्ष विगलद्वसनां मनोभू वेगादनङ्गरिपुरङ्गसमालिलिङ्ग भूयोऽपि भूयोऽपि विधृतवती मुपदाव्यदेवः वीर्यप्रमोक्षविकसत्परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै तत्तादृशस्त्वमववातनिकेतनाथ इति श्रीमन्नारायणीये देवानाममृतोद्बलत्वलोक्तिप्रकारवर्णनं नाम एकोनत्रिंशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ त्रिंशत्तमं दशकं वामनावतारवर्णनम् शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुः क्रतुवर्धिषुतोष्मा विक्रान्तिमान् भयनिलीनसुरां त्रिलोकीं चक्रे वशे स तव चक्रमुखादभीतः पुत्रातिदर्शनवशाद दितिर्विषण्णा तं काश्यपं निजपथिं शरणं प्रपन्ना त्वत्पूजनं ददुदितं हि पयोव्रताख्यं सा द्वादशाहमचरद्वयि भक्तिपूर्णा तस्या वदौ त्वयि निलीनमतेर्मुष्याः श्यामश्चतुर्भुजवपुः स्वयमाविरासीः नम्राञ्चतामिह भवत्तनयो भवेयं गोप्यं मदीक्षणमिति प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निदधत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपम् स्वाद्वादशी श्रवणपुण्यदिने भवन्तं पुण्याश्रमं तमभिवर्षति पुष्पवर्षैः हर्षाकुले सुरकुले कृततूर्यघोषे बद्ध्वाञ्जलिं जय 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 जयेति नुतः पितृभ्यां तं तत्क्षणे पटुतं मम वटुरूपमादाः तावत् प्रजापतिमुखैरुपनीयमौञ्जीदण्डाजिनाक्ष वलयादिभिरच्यमानः देदीप्यमानवपुरीशत्कृताग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधम् गात्रेण भाविमहिमोचितगौरवं प्राक् व्यावृण्वतेन धरणीं चलयन्नयासीः छत्रं परोष्म तिरणार्थ विवादधानः दण्डं च दानवजनेष्विव सन्निधातुं तां नर्मदोत्तरतटे अयमेधशालामासेदुषि त्वयिरुचा तव रुद्धनेत्रैः वास्वान् किमेष
दहनो नु सनत्कुमारः योगिनोपोयमिति शुक्रमुखैः शशङ्के आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिणिज्य पादौ तत्तोयमन्वधृतमूर्धनि तीर्थतीर्थं प्रह्लादवंशजतया द्विजेषु विश्वासतोऽनुतदिदम् दितिजोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यं सत्वं विभो गुरुपुरालय पालयेताः इति श्रीमन्नारायणीये वामनावतारवर्णनं नाम 30तमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयम् 31तमं दशकम् बलितर्पहरणवर्णनं नाम। प्रीत्या दैत्यस्तव तनुमः प्रेक्षणा सर्वतापि त्वामाराध्यन्नजित रचयन्नञ्जलिं सञ्जगाद मत्तः किन्ते समभिलषितं विप्रसूनो वदन्त्वम् वित्तं भक्तं भवनीवापि सर्वं प्रदास्ये कामक्षीणां बलिगिरमुपाकर्ण्य कारुण्य पूर्णयस्त्योक्त्येकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रय परिमितां पार्थयामासि तत्त्वं सर्वं देहीति तु निगदिते कस्य हास्यन्न वा स्यात् विश्वेशं मातृपदमिह किं याचसे बालिशत्वम् सर्वां भूमिं वृणु किममुनेत्यालपद्मां सदृप्यन् यस्माद्रप्ता दर्पात् त्रिपदपरिपूर्त्यक्षमक्षेपवादान् बन्धन् चासावगमद तदर्थोऽपि गाढोपशान्त्यै पादत्रय्या यति न मुदितो विष्ठपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामे ततोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणात्तम् मामादेयं हरिरयमिति व्यक्तमेवाभभाषे यात्यत्येव यति स भगवन् पूर्णकामोऽस्मि सोऽहम् दास्याम्येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या जितदयितया दत्तपादाय तुभ्यम् चित्रं चित्रं सकलमपि सर्पापयत्थोय भूपूर्वम् निस्सन्देहं दितिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुर्षयः सामरा पुष्पवर्षम् दिव्यं रूपं तव च ददितं तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृधदव धीकृत्य विश्वाण्डभाण्डम् तत्पादाग्रं निजपदगतं पुण्डरीकोद्भवोऽसौ पुण्डितो यैरसि च पुनाद्यज्जलं विश्वलोकान् हर्षोत्कर्षात् सुबहुनृते खेचरैरुत्सवेऽस्मिन् वेरिं विघ्नन् भवनमचरज्जाम्बवान् भक्तिशाली तावत्येत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धाः देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन्
कालात्मायं वसति पुरतो यद्वशात् प्राग्जिता स्मः किं वो युद्धैरिति बलिगिरा तेतपातालमापुः पाशैर्बद्धं पदकपदिना दैत्यमुच्चैरवादीः तार्तीकन्दिशमव पदं किन्न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन्नित्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्त्ववीत्वान् दर्पोच्छित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्ते स्तुत्रिदिववजि विजयी वासवत्वं च पश्चात् मत्स्यायुज्यं भज च गृह्णावलित्वम् विप्रैः सन्तानितमकवरः पाहि वातालयेश इति श्रीमन्नारायणीये बलिदर्पहरणवर्णनं नाम एकत्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वात्रिंशत्तमं दशकं मत्स्यावतारवर्णनम् पुरा हयग्रीवमहासुरेण षष्ठान्तरान्तोऽद्यतकान्तकल्पे निद्रोन्मुगम् ब्रह्मसुगाधृतेषु वेदेष्वदित्सकिलमत्यरूपम् सत्यव्रतस्य द्रमिलादि भर्तुः नदीजले तर्पयतस्तदानीम् कराञ्जलौ सञ्ज्वलिताकृतिस्त्वमद्य अदृष्ट्यथा कश्चन बालमीनः क्षित्तञ्जले त्वां चकितं विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहम् स्वल्पैरहोभिः च कूपम् वापीं सरश्चान्नशिते नशिषे विभो त्वम् योगप्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिम् पृष्ठो मुना कल्पदिदृक्षुमेनम् सप्ताहमास्वेति वदन्न यासीः प्राप्ते तदुक्ते हनिवारिदारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिण्युद्घूर्णमानशरणय्ययौ त्वाम् दुरान्त्वदादेशकरीमवाप्तां नौरूपिणीमारुरुहुस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुदे राविरभूर्महीयान् यशाकृति योजनलक्षदीर्घाम् ददानमुच्चैस्तरतेजसत्त्वाम् निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वदुङ्गशृङ्गे तरणिम् बबन्धुः आकृष्टनौके मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानोऽनुबरेण तेन ज्ञानपरञ्चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रत भूमिमफं तम् वैवस्वताख्यमनुमादधान क्रोधदयग्रीवमभिधृतो भूः स्वथुङ्गशृङ्गक्षमवक्षसन्तम् निपात्य दैत्यं निगमान् गृहीत्वा विरिञ्चये प्रीतगृहृदे ददानः प्रभञ्जनागा रपते प्रयाहाः इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम द्वात्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते
నారాయణాఖిల గురో భగవన్ నమస్తే.